अथ ध्यानम्। कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः। पुल्लेन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्गमुरारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कलवेणुवादनपरं दिव्याङ्गभूषणं भजे। ध्यानम्। ॐ क्लीं देवः कामदेवः कामबीजः शिरोमणिः श्रीगोपालो महीपालः सर्ववेदाङ्गपारगः धरणीपालको धन्या पुण्डरीकः सनातनः गोपतिर्भूपतिः प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगद्वसु मत्स्यो भीमः कुवर्ता कर्ता वाराहमूर्तिमान् नारायणो हृषीकेशो गोविन्दो गरुडध्वज गोकुलेन्द्रो महाचन्द्र शर्वरिप्रियकारकः कमलामुखलोलाक्ष पुण्डरीकशुभावः दुर्वासा कपिलो भौमा सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्र कालिन्दी प्रेमपूरकः गोपस्वामी गोकुलेन्द्रो गोवर्धनवरप्रदः नन्दाली गोकुलत्राता दाता दारिद्र्यभञ्जनः सर्वमङ्गलदाता च सर्वकामप्रदायकः आदिकर्ता महीभर्ता सर्वसागरसिन्धुजः गजगामी गजौद्धारी कामी कामकलानिधिः कलङ्करहितश्चन्द्रो बिम्बास्यो बिम्बसत्तमः मालाकारः कृपाकारः कोकिलास्वरभूषणः रामो नीलाम्बरो देवो हरिदुर्गममर्दनः सहस्राक्षपुरी भेत्ता महामारी विनाशनः शिवः शिवतमो वेता बलारातिप्रपूजकः कुमारी वरदायी च वरेण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुदारधिः श्रीमति श्रीनिधि श्रीमान् मापतिं प्रतिराजः वृन्दापतिः कुलग्रामी धामी ब्रह्म सनातनः रेवतीरमणो राम चञ्चलश्चारुलोचनः रामायणशरीरोऽयं रामी रामश्रियः पतिः शर्वरः शर्वरी शर्वः सर्वत्र शुभदायकः राधा राधैता राधे राधा चित्तप्रमोदकः राधारतिसुखोपेतो राधामोहनतत्परः राधावशीकरो राधा हृदयाम्भोजषट्पदः राधालिङ्गनसम्मोहो राधानर्तनकौतुकः राधा सञ्जातसम्प्रीतिः राधा कामफलप्रदः वृन्दावनिः कोशनीतिः कोकशोकविनाशकः चन्द्रापतिश्चन्द्रपतिः चन्द्रकोदण्डभञ्जनः रामो दाशरथी रामो भृगुवंशसमुद्भवः आत्मा रामोजितक्रोधो मोहो मोहान्धभञ्जनः वृषभानुर्भवो भाव काश्यपे करुणानिधिः कोलाहलो हरिहारी हेली हरप्रियः। राधामुखाब्जमार्तण्डो भास्करो रविजो विधुः। विधिर्विधाता वरुणो वारुणो वारुणिप्रियः। रोहणि हृदयानन्दे वासुदेवात्मजो बली। लीलाम्बरो रोहिणेयो जरासन्धवलो मलः। नागो नवाम्भो विरदो विरहा वरदो बली। गोपदो विजयी विद्वान् शिपिविष्टः सनातनः। परशुरामचोग्राही वरग्राही शृगालः। दमघोषोपदिष्टा च रथग्राही सुदर्शनः। वीरपत्नी यशस्वाला जराव्याधिघातकः। द्वारकावासतत्त्वज्ञो हुताशनवरप्रदः। यमुना वेगसंहारी नीलाम्बरधरः प्रभुः। विभुशरासनो धन्वी गणेशो गणनायकः। लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंशविनाशनः। वामनो वामनीभूतो वामनो वामनारुहः। यशोदानन्दनः कर्ता यमलार्जुनमुक्तिदः। उलूकली महामानी दामबद्धा प्रैषमी। भगवान् भगवान् केशवाचाधारकः। केशः मधुहामोही वृषासुरविघातकः। अघासुरविनाशी च पूतनामोक्षदायकः। कुब्जा विनोदी भगवान् कंसमृत्युर्महामखी। अश्वमेधो वाजपेयो गोमनो नरमेधवान्। गन्धर्वकोटिलावण्य चन्द्रकोटिसुशीतलः। रविकोटिप्रतीकाश।